मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पुर्वारुकमिन्दनान्मुख्यामुखी यमावृता स्वाहा। मृत्युञ्जयाय नमः। सर्वं श्रीज्ञेश्वरात्मकं लक्ष्मी सुदर्शनाय नमः। श्री लक्ष्मी सुदर्शनाय नमः। ॐ अस्य श्री सुदर्शन महामन्त्रस्य भिद्बुधः भगवान् मुनिः अनुष्टुप्छन्दः श्री सुदर्शनो देवता। ॐ बीजं ॐ शक्तिः भक्तेरगवान् सर्वत्र सर्वतो रक्षणार्थे अवनेन विनियोगः। ॐ आं